भवत्वरा स्वाहा गणादेः पूर्वमुच्चार्य वर्णादेः स्वरनन्तरम् अनुस्वारः परतरः मर्ते पुरुषितं तारेण रुद्धम् एकत्वमनुस्वरूपम् नकारः पूर्वरूपम् मकारो मध्यमरूपम् अनुस्वारस्याहन्त्यरूपम् बिन्दुरुत्तररूपम् नादस्कन्धानम् सगुम्यता सन्देः शैषा गणेश विद्या गणकविदेन दुर्गाय प्रीचन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् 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 स्वाहा एकदन्तं दुर्हस्तं विप्राणं मोचितध्वजं रक्तं लम्बोदरं तोर्पकर्णकं रक्तवासुदं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः स्वभोजनं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतत्वस्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां स्वाहा व्यासपदगे नमो गणपतगे नमः प्रपदपदगे नमस्ते तुलम्बो समादेकं ताज विद्यविनाशने दिवदुदाय वरदमूर्तये नमो नमः स्वाहा